अहम् उत्तरं वदामि, भवती प्रश्नं करोति वा? उत्तमम्। बालकः जलं पिबति। बालकः किं पिबति? उत्तमम्। सीता पुस्तकं पठति। सीता किं पठति? उत्तमम्। जननी पाठशालां गच्छति। जननी कुत्र गच्छति? उत्तमम्। पुस्तकं हस्ते अस्ति। पुस्तकं कुत्र अस्ति? उत्तमम्। उपनेत्रं पेटिकायाम् अस्ति। उपनेत्रं कुत्र अस्ति? उत्तमम् उत्तमम्। दूरवाणी अत्र अस्ति। दूरवाणी कुत्र अस्ति? समीचीनम्। पञ्च अङ्गुल्यः सन्ति। कति सन्ति? कति उत्तमम् अङ्गुल्यः सन्ति? उत्तमम् उत्तमम्। पञ्च पाण्डवाः सन्ति। कति पाण्डवाः सन्ति? उत्तमम् उत्तमम्। 10 आसन्दाः सन्ति। कति आसन्दाः सन्ति? उत्तमम्। रामः पञ्चवादने उत्तिष्ठति। रामः कदा उत्तिष्ठति? सम्यक्। गणेशः शुक्रवासरे आगच्छति। गणेशः कदा आगच्छति? उत्तमम्। अद्य सोमवासरः। कदा सोमवासरः? उत्तमम्। परश्वः गुरुवासरः। कदा गुरुवासरः? समीचीनम् समीचीनम्। जलं मेघतः पतति। जलं कुतः पतति? उत्तमम्। पेटिका हस्ततः पतति। पेटिका कुतः पतति? समीचीनम्। रामः विद्यालयतः आगच्छति। रामः कुतः आगच्छति? उत्तमम्। अहम् इतः गच्छामि। भवान् कुतः गच्छति? समीचीनम्। जनकः ततः आगच्छति। जनकः कुतः आगच्छति? उत्तमम्। व्याघ्रः शीघ्रं धावति। व्याघ्रः कथं धावति? उत्तमम्। मम आरोग्यं सम्यक् अस्ति। भवन्तः आरोग्यं कथम् अस्ति? भवतः आरोग्यं। भवतः आरोग्यं कथम् अस्ति? ಇನ್ನೊಂದ್ಸಲ. भवतः आरोग्यं कथम् अस्ति? उत्तमम्। रामः शनैः वदति। रामः कथं वदति? उत्तमम्। विमानम् उच्चैः शब्दं करोति। विमानं कथं शब्दं करोति? उत्तमम्। अहं ज्ञानार्थं पठामि। भवान् किमर्थं पठति? उत्तमम्। गणेशः पठनार्थं ग्रन्थालयं गच्छति। गणेशः किमर्थं ग्रन्थालयं गच्छति? उत्तमम्। जननी पाकार्थं पाकशालां गच्छति। जननी किमर्थं पाकशालां गच्छति? उत्तमम्। वदतु किं किं? कुत्र कुत्र? कति कति? कदा कदा? कुतः कुतः? कथं कथं? किमर्थं किमर्थं? किं कुत्र किं? कुत्र? कति कदा कति? कदा? कुतः कथं कुतः? कथं? किमर्थं। किमर्थम्? उत्तमम् उत्तमम्। प्रश्नं करोति वा? एकम् एकं स्वीकृत्य प्रश्नं करोति वा? भवान्
किं खादितवान्? उत्तमम्। अहं फलं खादितवान्। ग्रन्थालयः कुत्र अस्ति? ग्रन्थालयः विद्यालयस्य पुरतः अस्ति। उत्तमम्। कति शुनकाः सन्ति? 10 शुनकाः सन्ति। उत्तमम्। भवान् कदा आगच्छति? अहं रविवासरे आगच्छामि। जनकः कुतः आगतवान्? जनकः आपणतः आगतवान्। मम वस्त्रं कथम् अस्ति? भवत्याः वस्त्रं सम्यक् अस्ति। भवान् किमर्थं खादति? अहं बुभुक्षा निवारणार्थं खादामि। उत्तमम्। पुनः वाक्यं वदतु। बालकः किं पठति? बालकः संस्कृतं पठति। लेखनी कुत्र अस्ति? लेखनी मम कोशे अस्ति। कति पुस्तकानि सन्ति? 20 पुस्तकानि सन्ति। वृष्टिः कदा आगच्छति? वृष्टिः इदानीम् आगच्छति। प्रकाशः कुतः आगच्छति? प्रकाशः सूर्यतः आगच्छति। मधुरं कथम् अस्ति? मधुरं सम्यक् अस्ति। भगवद्गीता किमर्थं पठति? अहं ज्ञानार्थं भगवद्गीतां पठामि। उत्तमम्। समीचीनम्।